वराहकवचम् आद्यं रङ्गमिति प्रोक्तं विमानं रङ्गसंज्ञितं श्रीमुष्णं वेङ्कटाद्रिं च शालग्रामं च नैमिषं तोयाद्रिं पुष्करं चैव नरनारायणाश्रमम् अष्टौ मे मूर्तयः सन्ति श्वं व्यक्ता महीतले। श्रीसूत उवाच श्रीरुद्रमुखनिर्णीतमुरारिगुणसत्कथा सन्तुष्टा पार्वती प्राह शङ्करं लोकशङ्करं। पार्वती उवाच श्रीमुष्णेशस्य माहात्म्यं वराहस्य महात्मनः श्रुत्वा तृप्तिर्न मे जाता मनः कौतूहलायते श्रोतुं तद्देव माहात्म्यं तस्माद्वर्णय मे पुनः। श्रीशङ्कर उवाच शृणु देवी प्रवक्ष्यामि श्रीमुष्णेशस्य वैभवं यस्य श्रवणमात्रेण महापापैः प्रमुच्यते। सर्वेषाम् एव तीर्थानां तीर्थराजोऽभिधीयते। नित्यपुष्करिणी नाम्नी श्रीमुष्णेया च वर्तते। जाता श्रमापहा पुण्य वराहश्रमवारिणा विष्णुरङ्गुष्ठसंस्पर्शात् पुण्यदा खलु जाह्नवी। विष्णोः सर्वाङ्गसम्भूता नित्यपुष्करिणी शुभा महानदी सहस्रेण नित्यदा सङ्गता शुभा। सकृत् स्नात्वा विमुक्तागः सद्यो याति हरेः पदम् तस्या आग्नेयभागे तु अश्वत्थाचार्ययोदके स्नानं कृत्वा पिप्पलस्य कृत्वा चापि प्रदक्षिणं दृष्ट्वा श्वेतवराहं च मासमेकं नयेद्यदि कालमृत्युं विनिर्जित्य श्रिया परमयायुतः आधिव्याधिविनिर्मुक्तो ग्रहपीडाविवर्जितः भुक्त्वा भोगान् अनेकांश्च मोक्षम् अन्ते व्रजेत् ध्रुवम्। अश्वत्थमूलेऽर्कवारे नित्य पुष्करिणीतटे वराहकवचं जप्त्वा शतवारं जितेन्द्रियः क्षयापस्मारकुष्ठाद्यैः महारोगैः प्रमुच्यते। वराहकवचं यस्तु प्रत्यहं पठते यदि शत्रुपीडा विनिर्मुक्तो भूपतित्वम् अवाप्नुयात्। लिखित्वा धारयेद्यस्तु बाहुमूले गलेऽथवा भूतप्रेतपिशाचाद्याः यक्षगन्धर्वराक्षसाः शत्रवो घोरकर्माणो ये चान्ये विषजन्तवः नष्टदर्पा विनश्यन्ति विद्रवन्ति दिशो दश। श्रीपार्वती उवाच तत्ब्रूहि कवचं मह्यं येन गुप्तो जगत्त्रये सञ्चरेत् देववन्मर्त्यः सर्वशत्रुविभीषणः येनाप्नोति च साम्राज्यं तन्मे ब्रूहि सदाशिव। श्रीशङ्कर उवाच शृणु कल्याणि वक्ष्यामि वराहकवचं शुभं येन गुप्तो लभेन्मर्त्यो विजयं सर्वसम्पदम् अङ्गरक्षाकरं पुण्यं महापातकनाशनं सर्वरोगप्रशमनं सर्वदुर्ग्रहनाशनं विषाभिचारकृत्यादि शत्रुपीडानिवारणं नोक्तं कस्यापि पूर्वं हि गोप्यात् गोप्यतरं यतः वराहेण पुरा प्रोक्तं मह्यं च परमेष्टिने विद्येषु जयदं देवी शत्रुपीडानिवारणं वराहकवचात् गुप्तो नाशुभं लभते नरः। वराहकवचस्य ऋषिर्ब्रह्मा प्रकीर्तितः छन्दोनुष्टुप् तथा देवो वराहो भूपरिग्रहः प्रक्षाल्य पादौ पाणी च संयगाचम्यवारिणा कृतस्वाङ्गकरन्यासः सपवित्र उदयङ्मुखः। ॐ भूर्भुवः सुवरिति नमो भूतपतयेऽपि च नमो भगवते पश्चात्
वराहाय नमस्तता एवं षडङ्गं न्यासं च न्यषेदं गुलिषु क्रमात्। नमः श्वेतवराहाय महाकोलाय भूपते यज्ञाङ्गाय शुभाङ्गाय सर्वज्ञाय परात्मने श्रवतुण्डाय धीराय परब्रह्मस्वरूपिणे वक्रदंष्ट्राय नित्याय नमोऽन्त्यैर्नामभिः क्रमात्। अङ्गुलिषु निषेद्विद्वान् करपृष्ठतलेष्वपि ध्यात्वा श्वेतवराहं च पश्चात् मन्त्रम् उदीरयेत्। विनियोगः ॐ अस्य श्रीवराहकवचस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः वराहो भूपरिग्रहदेवता श्रीवराहप्रीत्यर्थे जपे विनियोगः। ध्यानम् ॐ श्वेतं वराहवपुषं क्षितिमद्धरन्तं शङ्घारी सर्ववरदाभययुक्तबाहुं ध्यायेन्निजैश्च तनुभिः सकलैरुपेतं पूर्णं विभुं सकलवाञ्छितसिद्धयेजं। कवचं वराहः पूर्वतः पातु दक्षिणे दण्डकान्तकः हिरण्याक्षः पातु पश्चिमे गदयायुतः उत्तरे भूमिहृत् पातु अधस्तात् वायुवाहनः ऊर्ध्वं पातु हृषिकेशो दिग्विदिक्षु गदाधरः प्रातः पातु प्रजानाथः कल्पकृत्सङ्गमेवतु मध्याह्ने वज्रकेशस्तु सायाह्ने सर्वपूजितः प्रदोषे पातु पद्माक्षो रात्रौ राजीवलोचनः निशीन्द्रगर्वः पातु पातुषः परमेश्वरः अटव्याम् अग्रजः पातु गमने गरुडासनः स्थले पातु महातेजाः जले पात्ववनीपतिः गृहे पातु गृहाध्यक्षः पद्मनाभः पुरोवतु झिल्लिकावरदः पातु स्वग्रामे करुणाकरः रणाग्रे दैत्यः पातु विषमे पातु चक्रभृत् रोगेषु वैद्यराजस्तु पोलो व्याधिषु रक्षतु तापत्रयात् तपोमूर्तिः कर्मपाशाच्च विश्वकृत् क्लेशकालेषु सर्वेषु पातु पद्मापतिर्विभुः हिरण्यगर्भः संस्तुत्यः पादौ पातु निरन्तरं गुल्फौ गुणाकरः पातु जङ्घे पातु जनार्दनः जानू च जयकृत् पातु पातूरु पुरुषोत्तमः रक्ताक्षो जगने पातु कटिं विश्वम्भरोऽवतु पार्श्वे पातु सुराध्यक्षः पातु कुक्षिं परात्परः नाभिं ब्रह्मपिता पातु हृदयं हृदयेश्वरः महादंष्ट्रः स्तनौ पातु कण्ठं पातु विमुक्तिदः प्रभञ्जनपतिर्बाहु करौ कामपितावतु हस्तौ हंसपतिः पातु पातु सर्वाङ्गुलीर्हरिः सर्वाङ्गश्चेबुकं पातु पातोष्टौ कालनेमिः मुखं तु मधुः पातु दन्तान् दामोदरोऽवतु नासिकाम् अव्ययः पातु नेत्रे सूर्येन्दुलोचनः पालं कर्मफलाध्यक्षः पातु कर्णौ महारथः शेषशायी शिरः पातु केशान् पातु निरामयः सर्वाङ्गपातु सर्वेशः सदा पातु सतीश्वरः। इतिदं कवचं पुण्यं वराहस्य महात्मनः यः पठेत् शृणुयाद्वापि तस्य मृत्युर्विनश्यति तं नमस्यन्ति भूतानि भीताः साञ्जलिपाणयः। राजदस्यु भयं नास्ति राज्यभ्रंशो न जायते यन्नामस्मरणान् भीताः भूतवेतालराक्षसाः महारोगाश्च नश्यन्ति सत्यं सत्यं वदाम्यहं कण्ठे तु कवचं बद्ध्वा वन्द्या पुत्रवती भवेत् शत्रुसैन्यक्षयप्राप्तिः दुःखप्रशमनं तथा उत्पातदुर्निमित्तादि सूचितारिष्टनाशनं ब्रह्मविद्याप्रबोधं च
लभते नात्र संशयः। धृत्वेदं कवचं पुण्यं मान्धाता परवीरः। जित्वा तु शाम्बरीं मायां दैत्येन्द्रानवदीतक्षणात्। कवचेनावृतो भूत्वा देवेन्द्रोऽपि सुरारिः। भूम्योपदिष्टकवचधारणान् नरकोऽपि च सर्वावत्यो जयी भूत्वा महतीं कीर्तिम् आप्तवान्। अश्वत्थमूलेऽर्कवारे नित्यपुष्करिणीतटे वराहकवचं जप्त्वा शतवारं पठेद्यदि अपूर्वराज्यसम्प्राप्तिं नष्टस्य पुनरागमं। लभतेन्नात्र सन्देहः सत्यम् एतान् मयोदितं। जप्त्वा वराहमन्त्रं तु लक्ष्यम् एकं निरन्तरं। दशांशं तर्पणं होमं पायसेन घृतेन च कुर्वन् त्रिकालसन्ध्यासु कवचेनावृतो यदि भूमण्डलाधिपत्यं च लभतेन्नात्र संशयः। इदम् उक्तं मया देवी गोपनीयं दुरात्मनां। वराहकवचं पुण्यं संसारार्णवतारकं महापातककोटिघ्नं भुक्तिमुक्तिफलप्रदं। वाच्यं पुत्राय शिष्याय सद्वृत्ताय सुधीमतेत्। श्रीसूत उवाच इति प्रत्युर्वचः श्रुत्वा देवी सन्तुष्टमानसा विनायकगुहं पुत्रौ प्रपेदे द्वौ सुरार्चितौ। कवचस्य प्रभावेन लोकमाता च पार्वती। य इदं शृणुयान्नित्यं यो वा पठति नित्यशः स मुक्तः सर्वपापेभ्यो विष्णुलोके महीयते। इति स्कान्दपुराणे श्रीवराहकवचं सम्पूर्णम्।